अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। कारिका पंचषष्टि कारिका समाप्ता। अग्रिमा कारिका इदानीम् अग्रिमा कारिका तस्याविधेय भावेन यशब्द समवस्थितः तस्याप्युच्चारणे रूपम् अन्यत् तस्मात् विविच्यते इति एतावत् पर्यन्तम् अस्माकम् अभवत्। तर्हि अस्मिन् प्रकरणे इतोपि द्वित्राः कारिकाः सन्ति तत्र 69 पर्यन्तं। तर्हि इदानीं 66 षट्षष्टितमा कारिका। पूर्वं वृद्ध्यादयो यथा शब्दाः स्वरूपोपनिबन्धनाः इति तत्र विवृतमासीत्। तस्मिन् विषये पुनः उपपादनं करोति। एषा कारिका अस्ति। प्राक्सप्निना इदः आरम्भः करणीयः इदानीम् अस्माभिः। वयम् एवं कुर्मः। तत्र वृद्ध्यादयो यथा शब्दाः स्वरूपोपनिबन्धनाः इति विषयः उक्तः। तस्मिन् विषये पुनः इतोपि तत्र अन्वयक्रमं विवक्षाविषयं प्रतिपादयति। यदा वृद्ध्यादीनां शब्दानां संज्ञानाम् आदैचादि शक्तिभिः सह यः सम्बन्धः भवति शक्तिग्रहः भवति। पदपदार्थयोः सम्बन्धः शक्तिः। एकसंज्ञा अनन्तरम् एका संज्ञा, तयोः यः सम्बन्धः यदा ज्ञानादि तस्य शक्तिग्रहः इति उच्यते। शक्तिग्रहः इति शक्तेः ग्रहणं। शक्तिः नाम पदपदार्थयोः सम्बन्धः इत्यर्थः। एकस्मात् पदात् अयम् अर्थो बोद्धव्य इति ईश्वरेच्छा शक्ति। शक्ति इत्युक्ते तदेव। अस्मात् शब्दात् अयम् अर्थो बोद्धव्यः इति ईश्वरेच्छा शक्ति। तस्य ग्रहणं भवति, तदेव अवगमनं भवति। शक्तिग्रहः इत्युच्यते। तर्हि वृद्ध्यादीनाम् आदैचित्यादिभिः सह यः शक्ति भवति, शक्तिग्रहः यदा भवति तत्र वृद्धिपदस्य अनन्तरम् आदैच् पदस्य च मिथः अभेदविवक्षापि भवितुमर्हति, भेदविवक्षापि भवितुमर्हति। वृद्धि आदैच् अथवा वृद्ध्यादयः आदैचादयः, तत्र एतयोः मध्ये यदि अभेदविवक्षा भवति तर्हि आदैचित्यस्य प्रथमा विभक्ति भवति। यदि भेदविवक्षा भवति तर्हि आदैचित्यस्य षष्ठी विभक्ति भवति। तत् कथम् इति भवति इति एतया कारिकया प्रतिपाद्यते। यत्र अभेदविवक्षा भवति तत्र आदैचः प्रथमा, यत्र भेदविवक्षा भवति तत्र आदैचः षष्ठी इत्येवं भवति। तस्मिन् विषये इदानीम् अग्रे तत् कथं भवति इति अग्रे प्रतिपादयति। कारिकां पठामः। कारिकां पठित्वा विवरणं कुर्मः। प्राक्संज्ञाभिसम्बन्धात् प्राक्संज्ञाभिसम्बन्धात्
संज्ञारूपपदार्थिका संज्ञा रूपपदार्थिका पदार्थिका षष्ठ्याश्च प्रथमायाश्च षष्ठ्याश्च प्रथमायाश्च निमित्तत्वाय कल्पते निमित्तत्वाय कल्पते पुनरेकवारं प्राक्सप्निनाभिसम्बन्धात् प्राक्संज्ञाभिसंबन्धात् अज्ञारूपपदार्थिका संज्ञारूपपदार्थिका षष्ठ्याश्च प्रथमायाश्च षष्ठ्याश्च प्रथमायाश्च निमित्तत्वाय कल्पते निमित्ताय कल्पते प्राक् सप्निना अभिसम्बन्धात् सप्ज्ञा रूपपदार्थिका षष्ठ्याः च प्रथमायाः च निमित्तत्वाय कल्पते इति पदच्छेदः। प्राक् सप्निना अभिसम्बन्धात् सप्ज्ञा रूपपदार्थिका षष्ठ्याश्च प्रथमायाश्च निमित्तत्वाय कल्पते इति पदच्छेदः। अन्वयक्रमं पश्यामः। सप्निना इति उक्तम्। सप्निना इति आदैच् अथवा अदेङ् इत्यादयः सप्निनः। एवमस्ति खलु। सप्नि नाम आदैच् भवति, अदेङ् भवति, टिसप्ज्ञा भवति, क्सप्ज्ञा भवति। एते सर्वे सप्निनः, एते सर्वे सप्निनः। तर्हि सप्निना इत्युक्ते आदैच् अदेङ् इत्यादि सप्निभिः सह तत्र ब्राकेट् मध्ये देयं, तत्र अस्माभिः विशेषतया स्वीकरणीयं भेदेन अभेदेन वा। सप्निना भेदेन अभेदेन वा अभिसम्बन्धात् प्राक् सप्निना सह भेदरूपेण वा अभेदरूपेण वा सप्ज्ञायाः अभिसम्बन्धः भवति ततः पूर्वम् इति। तस्मात् प्राक् किं भवति? सम्बन्धात् प्राक् सा सप्ज्ञा रूपपदार्थिका भवति। पूर्वं तु किं भवति? सा सप्ज्ञा अर्थात् सप्निना सह अभिसम्बन्धात् प्राक् सा सप्ज्ञा रूपपदार्थिका भवति। रूपपदार्थिका भवति इति उक्तम्। रूपपदार्थिका रूपपदार्थिका इत्युक्ते स्वं रूपं दर्शयति, केवलं वृद्धि इति। कारणं भवन्तः पूर्वं किं नास्ति? आदैच् इति सप्ज्ञा सह यदि सप्ज्ञायाः सम्बन्धः पूर्वं सप्ज्ञानन्तरं पुनः आदैच् अर्थः भवति। तर्हि सप्ज्ञा सप्नि सम्बन्धात् पूर्वं प्राक् वृद्धिशब्दः स्वं रूपं दर्शयति। वृद्धि इति स्वं रूपं दर्शयति, आदैच् न दर्शयति। किमर्थम् आदैचित्यम् इति आदैचं न बोधयति? कारणम् इदानीम् अभिसम्बन्धः न जातः। अभिसम्बन्धानन्तरम् आदैच् बोधः भवति। परन्तु सप्निना सह सप्ज्ञायाः अभिसम्बन्धात् प्राक् पूर्वं सप्ज्ञा केवलं स्वं रूपं दर्शयति। स्वं रूपं दर्शयति। यदा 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 वृद्धि इति वृद्धि तं केवलं वृद्धिं दर्शयति, गुणः इति गुणं दर्शयति। स्वं रूपं अर्थात् स्वं रूपं बोधयति इत्यर्थः। वृद्धि इति रूपं बोधयति अथवा गुणः इति रूपं बोधयति। तत्र सप्निनः बोधकत्वं न भवति। कारणं किं? सप्निनः बोधकत्वं किमर्थं नास्ति?
एतेन कारणेन नास्ति, तयोः द्वयोः मध्ये सम्बन्धः इदानीं कल्पितः नास्ति। सप्ज्ञासप्निनोः अभिसम्बन्धः नास्ति इदानीं, ततः प्राक् पूर्वं सप्ज्ञा केवलं स्वं रूपं दर्शयति। यदा वृद्धि इति शब्दः वृद्धि इति स्वं रूपं दर्शयति, गुणः इति शब्दः गुणः इति स्वं रूपं दर्शयति, न तु अतेङ् इति वा न तु आदैच् इति। कारणम् इदानीं किमस्ति, सम्बन्धः निश्चितः नास्ति, अभिसम्बन्धः निश्चितः नास्ति, सप्ज्ञा सप्नि। तस्मात् इदानीं पुनः पश्यामः, सप्निना भेदेन अभेदेन वा अभिसम्बन्धात् प्राक् एका सप्नि एका सप्ज्ञा। तर्हि या सप्ज्ञा सा सप्निना सह यावत्पर्यन्तम् अभिसम्बन्धः न भवति, एतस्य सप्निनः एषा सप्ज्ञा, एतस्याः सप्ज्ञायाः एषा सप्नी इति अभिसम्बन्धात् प्राक् सा सप्ज्ञा रूपपदार्थिका भवति। सा केवलं स्वं रूपं दर्शयति, रूपपदार्थिका भवति इत्यर्थः। तदनन्तरं पश्चात् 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 इत्युक्ते इदानीम् अभिसम्बन्धः जातः। कयोः अभिसम्बन्धः जातः? सप्ज्ञासप्निनोः अभिसम्बन्धः जातः। पूर्वम् अभिसम्बन्धात् प्राक् आसीत्, इदानीं पश्चात्। पश्चात् इत्युक्ते अभिसम्बन्ध अनन्तरं शक्तिग्रहः भवति, तद् स एव शक्तिग्रहः इत्युच्यते। शक्तिग्रहः नाम किमस्ति? शक्तिग्रहः नाम पदपदार्थयोः सम्बन्धज्ञग्रहणं, सम्बन्धज्ञानं, सम्बन्धग्रहणं शक्ति, शक्तिग्रहः। पश्चात् भेदविवक्षायां यत्र भेदविवक्षा भवति तत्र वृद्धि तथा आदेच् एतयोः द्वयोः मध्ये यत्र भेदविवक्षा भवति तत्र षष्ठी प्रयोगः भवति। यत्र अभेदविवक्षायाम् अर्थात् वृद्धि तथा आदैच् एतयोः द्वयोः मध्ये अभेदविवक्षा यत्र भवति तत्र प्रथमायाश्च निमित्तत्वाय कल्पते। अर्थात् तत्र निमित्तत्वाय कल्पते, तत्र प्रथमायाः निमित्तरूपेण अभेदविवक्षा भवति, षष्ठ्याः निमित्तरूपेण भेदविवक्षा भवति। कथं भवति भेदविवक्षायाम् अभेदविवक्षायां? तत्र एवमस्ति, यत्र भेदविवक्षा भवति तत्र कथं भवति इति वदामि। आदैचां वृद्धिसप्ज्ञा स्यात् इति। कथं वाक्यं भवति? आदैचां वृद्धिसप्ज्ञा स्यात्। आदैचाम् इति षष्ठी। तत्र किमस्ति पश्यतु, तत्र भेदविवक्षा अस्ति। आदैच् इति भिन्नम्, आदैचाम् आदैच् इत्यस्य वृद्धिसप्ज्ञा। तर्हि द्वौ भेदः जातः न। षष्ठी विभक्ति यत्र प्रयुज्यते तत्र भेदविवक्षा भवति एव, भेदः अस्ति एव, तत्रैव षष्ठी विभक्ति भवति। राज्ञः पुरुषः, राज्ञः पुरुषः इत्यत्र भेदविवक्षा अस्ति। राजा भिन्नः, पुरुषः भिन्नः। षष्ठी विभक्ति एवमेवं भवति। षष्ठी विभक्ति कुत्र भवति? सम्बन्धं दर्शयति। तर्हि तत्र भेदविवक्षा अस्ति एव। तर्हि भेदविवक्षायां कथं वाक्यं भवति? आदैचां वृद्धिसप्ज्ञा स्यात् इति षष्ठी विभक्ति भवति। अभेदविवक्षा अस्ति चेत् कथं भवति? आदैच् वृद्धिः। पश्यतु, तत्र आदैच् वृद्धिः, तत्र भेदः नास्ति, तत्र उभयमपि प्रथमा अस्ति। आदैच् वृद्धिः, तत्र भेदः नास्ति, तत्र अभेदविवक्षा अस्ति। तर्हि आदैचां वृद्धिसप्ज्ञा स्यात् इत्यत्र षष्ठी अनन्तरं भेदविवक्षा। एतयोः द्वयोः मध्ये सप्ज्ञासप्निनोः वृद्धि आदैचोः
अभेदविवक्षायां प्रथमा विभक्ति भवति इति तदेव तत्र उक्तं। तत्र पश्यतु, पश्चात् भेदविवक्षायां षष्ठ्याः अभेदविवक्षायां प्रथमायाश्च निमित्तत्वाय कल्पते। निमित्तत्वाय कल्पते इत्युक्ते ते षष्ठ्याः अनन्तरम् अभेदविवक्षायां प्रथमायाश्च निमित्तत्वाय कल्पते इति। तत्र निमित्तत्वाय कल्पते, सा संज्ञा निमित्तत्वाय कल्पते। सा संज्ञा रूपपदार्थिका षष्ठ्याः प्रथमायाश्च निमित्तत्वाय कल्पते इति। षष्ठी तस्यापि निमित्तरूपेण भवति, प्रथमा तस्यापि निमित्तरूपेण भवति, निमित्तत्वाय कल्पते इति। अर्थात् तत्र एतदेव वृद्धिपदं भेदभावेन अभेदभावेन आदैचः प्रथमा षष्ठी विभक्त्योः कृते निमित्तं भवति इति सारांशः। कथं भवति? एतद्वृद्धिपदं या संज्ञा सा भेदविवक्षया अभेदविवक्षया च आदैचः किम् आदैचः प्रथमा विभक्तेः षष्ठी विभक्तेः निमित्तं भवति। यदि वृद्धिशब्देन सह अभेदविवक्षा अस्ति चेत् आदैचः प्रथमा विभक्ति, वृद्धिशब्देन सह भेदविवक्षा भवति चेत् आदैचः षष्ठी विभक्ति। आदैचां वृद्धि संज्ञा स्यात्, आदैचां वृद्धि संज्ञा स्यात्। एवं तत्र सा एव संज्ञा पूर्वं रूपपदार्थिका, शक्तिग्रहात् पूर्वं रूपपदार्थिका, अथवा अभिसंबन्धात् प्राक् सा रूपपदार्थिका, पश्चात् भेदविवक्षायां षष्ठ्याः अभेदविवक्षायां प्रथमायाश्च निमित्तत्वाय कल्पते सा संज्ञा इत्यर्थः। एतावदेव तत्र एतस्मिन् विषये प्रतिपादनीयमिति। तत्र अधिकविवरणं तथा नास्ति। तर्हि सा एव संज्ञा आदैचः भेदभावेन षष्ठ्याः अभेदविवक्षया प्रथमायाश्च निमित्तं भवति इत्यर्थः। शक्तिग्रहात् पश्चात्, शक्तिग्रहात् पश्चात् इत्यर्थः। तर्हि एवम् एकं पुनरेकवारम् अन्वयं दृष्ट्वा अग्रे गच्छामः। संज्ञिना भेदेन अभेदेन वा ब्राकेट अभिसंबन्धात् प्राक् सा संज्ञा रूपपदार्थिका भवति। रूपपदार्थिका भवति। रूपपदार्थिका भवति। तदनन्तरं पश्चात् भेदविवक्षायां षष्ठ्याः सा संज्ञा पश्चात् भेदविवक्षायां षष्ठ्याः अभेदविवक्षायां प्रथमायाश्च निमित्तत्वाय कल्पते। वाक्यद्वयं स्मर्तव्यं। भेदविवक्षायाम् आदैचां वृद्धिसंज्ञा स्यात् इति प्रयोगः भवति। अभेदविवक्षायाम् आदैच् वृद्धिः इति प्रयोगः भवति। संज्ञा एका एव अस्ति, परन्तु तत्र उभयविवक्षा अस्ति। भेदविवक्षा अपि अस्ति, अभेदविवक्षा अपि अस्ति। वक्तुः इच्छा विवक्षा एवम् अस्ति। एकवारं पठामः, अग्रे गच्छामः। प्राक्सप्निनाभिसम्बन्धात् संज्ञारूपपदार्थिका षष्ठ्याश्च प्रथमायाश्च निमित्तं
निमित्तत्वाय कल्पते। निमित्तत्वाय कल्पते। इति एषा कारिका अत्र समाप्ता। इदानीम् अग्रिमा कारिका सप्तषष्टितमा कारिका। उक्तयोः प्रथमाषष्ठ्योः विषयविभागमाह। पुनरपि एकवारं तस्मिन् विषये प्रतिपादयति। उक्तयोः प्रथमाषष्ठ्योः अर्थात् पूर्वमुक्त सप्ज्ञासप्ज्ञिनोः उक्तयोः प्रथमाषष्ठ्योः अर्थात् पूर्वोक्त भेदभावेन प्रथमा षष्ठी अभेदभावेन तत्र प्रथमा इति प्रथमाषष्ठ्योः विषयविभागमाह। विषयविभागम् तत्र कथं तत्र विषयविभागः भवति इति अग्रे प्रतिपादयति। कथं निमित्तरूपेण भवति प्रथमायाः षष्ठेः च कथं निमित्तरूपेण भवति एषा संज्ञा इति विषये अग्रे प्रतिपादयति। कारिकां पठामः। कारिकां पठित्वा अग्रे गच्छामः। तत्रार्थवत्वात् प्रथमा संज्ञा शब्दाद् विधीयते। विधीयते। अस्येति व्यतिरेकश्च तदर्थादेव जायते। पुनरेकवारं तत्रार्थवत्वात् प्रथमा संज्ञा शब्दाद् विधीयते। अस्येति व्यतिरेकश्च तदर्थादेव जायते। तत्र अर्थवत्वात् प्रथमा संज्ञा शब्दात् विधीयते। अस्य इति व्यतिरेकः च तदर्थात् एव जायते इति पदच्छेदः। तत्र अर्थवत्वात् प्रथमा संज्ञा शब्दात् विधीयते। अस्य इति व्यतिरेकश्च तदर्थात् एव जायते इति तत्र पदच्छेदः। तत्र इत्युक्ते तयोः षष्ठी प्रथमा विभक्त्योः विषये इत्यर्थः। तत्र इत्युक्ते षष्ठी प्रथमा विभक्त्योः विषये संज्ञा शब्दात् इत्युक्ते यः संज्ञावाचकः शब्दः भवति तस्मात् अर्थवत्वात् संज्ञाः स्वं रूपम् इति अर्थेन सह तिष्ठति। तत्पूर्वमहम् उक्तवान् यदा अभिसम्बन्धात् पूर्वं संज्ञिना सह अभिसम्बन्धात् पूर्वं संज्ञायाः स्वं रूपम् इति बोधकत्वम् अस्ति। तस्मात् इत्यर्थः। तदेव अर्थवत्वात्। संज्ञायाः अपि अर्थवत्वम् अस्ति। स्वं रूपम् इति बोधकत्वम् अस्ति तस्य। वृद्धि इति वृद्धिं बोधयति केवलम्। आदैच्छिति न बोधयति। अर्थात् संज्ञानां स्वरूपबोधकत्वम् अस्ति। तर्हि स्वरूपः
यः अर्थः भवति तेन सह भवति। तेन कारणेन तस्य प्रथमा विभक्ति भवत्येव। तस्य प्रथमा विभक्ति भवति तेन कारणेन। संज्ञाशब्दात् अर्थवत्वमस्ति। तस्य अर्थवत्वमस्ति चेत् अर्थवदधातुर अप्रत्ययप्रातिपदिकमिति प्रातिपदिकसंज्ञा अस्ति एव। प्रातिपदिकसंज्ञा भवति चेत् केवलं वस्तुनिर्देशे प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमा विभक्ति भवत्येव। एवं खलु संज्ञा इति यदा वृद्धिः इति तस्य तु अर्थवत्वमस्ति। किम् अर्थवत्वमस्ति? तस्य स्वरूपम् इति अर्थं बोधयति। वृद्धि इति तस्य स्वरूपमस्ति खलु, तद् बोधयति। तर्हि स्वरूपं बोधयति चेत् तस्य अर्थवत्वमस्ति। कीदृश अर्थवत्वमस्ति? स्वं रूपम् इति अर्थवत्वमस्ति। अर्थात् वकारोत्तर ऋकारोत्तर गकारोत्तर धकारोत्तर इकारोत्तर विसर्गः इति कञ्चित् स्वरूपं दर्शयति। तस्य अर्थः प्राथमिकः अर्थः यावत्पर्यन्तं संज्ञिना सह अभिसम्बन्धः न भवति तावत्पर्यन्तं। संज्ञिना सह अभिसम्बन्धः भवति चेत् वृद्धिशब्दस्य आदैच्छिति अर्थः। तर्हि अभिसम्बन्धात् पूर्वं कश्चन तस्य स्वरूपं तु अस्ति एव। यदि स्वरूपं नाम अर्थः अस्ति, अर्थः अस्ति चेत् तद् अर्थवदस्ति। अर्थवदस्ति चेत् तस्य प्रातिपदिकसंज्ञा अस्ति। प्रातिपदिकसंज्ञा अस्ति चेत् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमा विभक्ति भवति तत्र। तेन संज्ञायाः प्रथमा विभक्ति तु भवत्येव इति आशयः। तदेव तत्र उक्तं। तत्र षष्ठी प्रथमा विभक्तेनां विभक्त्योः विषये संज्ञाशब्दात् अर्थात् संज्ञावाचकः यः शब्दः भवति तस्मात् अर्थवत्वात् तस्य अर्थवत्वमस्ति। अर्थवत्वमस्ति इति कारणेन प्रथमा विधीयते। प्रथमा विभक्ति तु भवत्येव। तत्र सूत्रद्वयं स्मरणीयम्। अर्थवत्वमस्ति इति कारणेन प्रातिपदिकसंज्ञा, अर्थवदधातुर अप्रत्यय प्रातिपदिकमिति प्रातिपदिकसंज्ञा, प्रातिपदिकसंज्ञा अस्ति इति कृत्वा तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमा विभक्ति तु प्राप्नोति एव। तर्हि तत्र संज्ञाशब्दात् अर्थवत्वात् संज्ञाशब्दात् प्रथमा विधीयते इति तस्य प्रथमभागस्य अर्थः। तत्र संज्ञाशब्दात् अर्थवत्वात् अथवा अर्थवत्वात् संज्ञाशब्दात् अर्थवत्वात् तदेव योग्यः अन्वयः। स एव योग्यः अन्वयः। संज्ञाशब्दात् अर्थवत्वात् प्रथमा विधीयते। अत्र किं भवति? यदि एवं संज्ञासंज्ञयोः भेदः नास्ति तत्र, तर्हि तत्र किं भवति? वृद्धपदाभिन्नम् आदैच् इति अर्थः भवति। वृद्धपदाभिन्नम् आदैच्। यदा तत्र कथं भवति इत्युक्ते वयम् एवं वदामः खलु, अयं देवदत्तः इत्यपि प्रयोगः अस्ति। अयं देवदत्तः, अयं रामः इत्यादि प्रयोगः भवति। एवमेव अस्य नाम देवदत्तः इत्यपि, अस्य नाम देवदत्तः इत्यपि प्रयोगः भवति। अयं देवदत्तः इतिवत् अस्य नाम देवदत्तः इत्यपि प्रयोगः भवति। अयं देवदत्तः इत्यत्र प्रथमा विभक्ति अस्ति। अयम् इति प्रथमा, देवदत्तः इति प्रथमा। यदि भेदविवक्षा भवति चेत् अस्य नाम देवदत्तः इति। अस्य नाम देवदत्तः इत्यत्र किं भवति? भेदविवक्षा भवति। तर्हि तत्र तस्मिन् विषये अग्रे वदति, अस्य वाचकः इति षष्ठी निमित्तं भवति। अस्य वाचकः, अस्य अर्थः एवं चिन्तयामः चेत् अस्य अर्थः इति, यदा उदाहरणं तत्र
वयं दृष्टवन्तः आदैचां वृद्धिः इति संज्ञा वृद्धिः इति अर्थः। तर्हि तत्र कस्य वाचकः इति कस्य तस्य इति अस्य इति स्वीकरणीयम्। अस्य इत्युक्ते वाचकः इति षष्ठी निमित्तम्। अस्य व्यतिरेकः च, व्यतिरेकः नाम भेदप्रतीति, भेदप्रतीति, व्यतिरेको नाम भेदप्रतीति, व्यतिरेकः च तदर्थादेव जायते, तदर्थादेव जायते। तत्र आदैच् रूप वृद्धि शब्दार्थं स्वीकृत्य जायते इत्यर्थः। अर्थात् तत्र अभेदरूपेणापि भवति, भेदरूपेणापि भवति। तत्र किञ्चित् अहं विवरणं करिष्यामि इदानीं, तदनन्तरं पुनः अन्वयं प्रति आगच्छामि। अर्थात् संज्ञाशब्दात् स्वरूपबोधकत्वं यत्र भवति तत्र प्रथमा विभक्ति। संज्ञासंज्ञिनोः यत्र भेदस्य विवक्षा नास्ति तत्र वृद्धिपदाभिन्नम् आदैच् इति बोधः भवति। यदा उदाहरणाय अयं देवदत्तः इत्यत्र संज्ञा देवदत्तः, संज्ञी अपि देवदत्तः, तयोः द्वयोः मध्ये भेदः विवक्षितः नास्ति, अभेदः अस्ति। अयं देवदत्तः, अयं देवदत्तः इत्यत्र संज्ञा देवदत्त शब्दः, संज्ञी अपि देवदत्तः, संज्ञा देवदत्त शब्दः, संज्ञी देवदत्तः। तर्हि एतयोः मध्ये भेदविवक्षा नास्ति। भेदविवक्षा नास्ति इति कृत्वा उभौ अपि पदौ उभे अपि पदे प्रथमा विभक्ति। पश्यतु, अयं रामः अथवा अयं देवदत्तः, अयं देवदत्तः इत्यत्र संज्ञासंज्ञिनोः अभेदः। तदनन्तरं यत्र भेदविवक्षा भवति तत्र षष्ठी विभक्ति भवति, तत्र षष्ठी विभक्ति भवति। आदैचां वाचकं वृद्धिपदम् इति भवति। आदैचां वाचकं वृद्धिपदम् अर्थात् आदैच् वाच्यं, वृद्धि वाचकम् इति अर्थः। वृद्धि वाचकम्, आदैच् वाच्यम् इति अर्थः। तत्र भेदविवक्षा अस्ति। तदेव उक्तं, भेदविवक्षायां षष्ठी विभक्तेः आदैचां वाचकं वृद्धिपदम् इति बोधः, आदैजाम् अत्र इति बोधः जायते। तत्र आदैजाम् इति षष्ठी भवति। कथं तस्य उदाहरणं? यदा अस्य नाम देवदत्तः इव, अस्य नाम देवदत्तः इत्यत्र स्पष्टं भेदविवक्षा अस्ति। अस्य नाम देवदत्तः। तत्र लौकिकदृष्टान्ते संज्ञी रामः, संज्ञा रामः अथवा संज्ञी देवदत्तः, संज्ञा देवदत्तः, एतयोः द्वयोः मध्ये भेदः विवक्षितः अस्ति। भेदविवक्षायामेव षष्ठी विभक्ति भवति। यत्र भेदविवक्षा नास्ति तत्र तु प्रथमा भवति। आशयः एवमस्ति, शब्दस्य स्वरूपे स्वरूपातिरिक्ते अर्थे च शक्ति अस्ति इति कथनस्य आशयः। कस्यापि शब्दस्य स्वरूपे तेन सह स्वरूपातिरिक्ते अर्थे, स्वरूपातिरिक्ते अर्थे
उभयत्रापि शक्तिः अस्ति शब्दस्य स्वरूपबोधनाय अपि शक्तिः अस्ति स्वरूपबोधनानन्तरं कस्यचित् अर्थस्य बोधनाय अपि शक्तिः अस्ति इत्यर्थः एतत् सर्वं किमर्थं वदति इत्युक्ते आग्नेय इति शब्दस्य स्वरूपं दर्शयितुमपि शक्तिः अस्ति लक्ष्यस्थ आग्नेय शब्दं दर्शयितुमपि तस्य सामर्थ्यम् अस्ति इति वक्तुम् अत्र प्रयोगः तर्हि स्पष्टं शब्दस्य तस्य स्वरूपस्य स्वरूपे स्वरूपातिरिक्ते अर्थे च शक्तिः अस्ति तत्र कारण अग्रिमकारिकायाम् इतोपि तत्र जातिव्यक्तिरूपेणापि एतस्य प्रतिपादनं भवति तदनन्तरं पश्यामः तर्हि इदानीं वयम् एतस्य कारिकायाः अर्थः इदानीं स्पष्टः जातः कथं तत्र संज्ञाशब्दात् अर्थवत्वात् प्रथमा विधीयते तदनन्तरं किमुक्तम् अस्य वाचकः इति तस्य वाचकः इति तदेव वदति खलु आदैचां वाचकः वृद्धि तस्य अस्य वाचकः इति षष्ठी निमित्तं भवति अस्य वाचकः इति षष्ठी निमित्तं व्यतिरेक एव अर्थात् भेदप्रतीतिरेव भवति अस्य वाचकः इत्यत्र भेदप्रतीतिरेव भवति अस्य अर्थः तदर्थादेव जायते अर्थात् व्यतिरेकः च तदर्थादेव जायते अर्थात् आदैच् रूप वृद्धिशब्दार्थादेव जायते इति अन्वयः अपि भवति व्यतिरेकः अपि भवति व्यतिरेकः नाम भेदप्रतीति पूर्वोक्त अभेदप्रतीति इत्यर्थः तावदेव वक्तव्यमस्ति अत्र तत्र अर्थवत्वात् तत्र संज्ञाशब्दात् अर्थवत्वात् प्रथमा विधीयते अस्य वाचकः इति षष्ठीनिमित्तः व्यतिरेकः च अर्थादेव तदर्थादेव जायते व्यतिरेकः च सः व्यतिरेकः च भेदभावः तदर्थादेव जायते इत्युक्ते तदर्थो नाम वृद्धिशब्दस्य यः अर्थः भवति तस्मादेव जायते कारणम् आदैच् इति आदैच् रूप वृद्धिशब्दार्थः तस्मादेव तत्र भेदप्रतीतिरपि भवति आदैचाम् इयं संज्ञा आदैचाम् इयं संज्ञा इति तत्र आदैच् रूप वृद्धिशब्दार्थः एव तत्र ततः एव व्यतिरेकः भेदः विजायते पठामः एकवारं तत्रार्थवत्वात् प्रथमा तत्रार्थवत्वात् प्रथमा संज्ञा शब्दाद् विधीयते संज्ञा शब्दात् विधीयते अस्येति व्यतिरेकश्च तदर्थादेव जायते अग्रिमा कारिका लघु लघु कारिकाः सन्ति अत्र एवं बहु विवरणं दीर्घं विवरणं नास्ति लघु लघु विवरणानि सन्ति अग्रिमा कारिका अस्ति त्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रमस्ति खलु पूर्वं वयं बहुवारम् एतस्मिन् विषये उक्तवन्तः शब्दस्य स्वं रूपं शब्दस्य स्वं रूपं संज्ञे
तत्र शास्त्रं प्रतिपादितं तद्विहाय इति तत्र उक्तमस्ति। तर्हि तस्मिन् विषये स्वं रूपम् इति सूत्रमेवं शक्तिभेदकल्पनया व्याख्याय जातिव्यक्तिभेदेन अन्यथा व्याचक्षाणानां मते पद्यद्वयेन आह। इदानीं पद्यद्वयं 68-69 तेन एतत् प्रकरणम् अत्र समाप्तं भवति। संरूपं शब्दस्य व्याख्या केचन जनाः अन्यप्रकारेण व्याख्यानं कुर्वन्ति। अर्थात भिन्न भिन्न व्यक्तिभिः उच्चार्यमाणे भिन्न भिन्न अग्निशब्दे अग्निशब्दत्वम् इति एकमेव भवति, तद् स्वरूपं भवति इति। अर्थात एकः देवदत्तः अपि अग्निशब्दः इति उच्चारितवान्, यज्ञदत्तः अपि अग्निशब्दः उच्चारितवान्, इतोपि अन्यः कोऽपि अस्ति सोऽपि अग्निशब्दः इति अग्निः इति उक्तवान्। तर्हि तत्र भिन्न भिन्न अग्निशब्दः आगतः। तर्हि तत्र भिन्न भिन्न अग्निशब्देषु अग्नित्वम् अग्निशब्दत्वम् एक एव भवति, तदेव तस्य स्वरूपं भवति, शब्दस्य संरूपम् इति। अनन्तरं शब्दस्य संरूपम् इत्युक्ते जाति। शब्द इत्युक्ते शब्दस्य इत्युक्ते शब्दरूपं व्यक्ति। अर्थात शब्दस्य इति शब्दरूपव्यक्तेः बोधः भवति, स्वरूपमिति तत्र शब्दत्वम् इति भवति। अर्थात किं भवति तत्र पुनः यदा वयं कारिकां पश्यामः तदा इतोपि स्पष्टं भवति। शब्दस्य स्वरूपम् अग्निशब्दत्वम् इति अर्थे व्यक्ति संज्ञा जाति संज्ञी इति अर्थः भवति। व्यक्ति संज्ञा जाति संज्ञी अर्थात यदा वयं एवं वदामः सूत्रे वर्तमानः अग्निशब्दः, सूत्रे वर्तमान अग्निशब्दः व्यक्ति, लक्ष्ये वर्तमानः अग्निशब्दः तस्य जाति इति किञ्चित् पूर्वं तदुक्तं। पूर्वं कथम् उक्तवन्तः वयं? पूर्वं वाच्यवाचकम् इति उक्तवन्तः। सूत्रे उच्चार्यमाणः अग्निशब्दः वाचकः, लक्ष्ये वर्तमानः अग्निशब्दः वाच्यः इति अस्माकं पूर्वविवरणम् आसीत्। इदानीं थोड़ा अलग ढंग से संरूपं शब्दस्य विवरणं करोति। अत्र तु सूत्रे उच्चार्यमाणः अग्निशब्दः व्यक्ति, लक्ष्ये वर्तमानः अग्निशब्दस्य जाति स्वरूपम् इति तत्र अर्थः भवति। इति व्यक्ति संज्ञा जाति संज्ञी एवम् अर्थः सिद्धः भवति इति विवरणं करोति अग्रिमकारिका। मीमांसकानामपि तेषाम् एवमस्ति। यदा जाति इति तस्मिन् विषये मीमांसकानामपि एवमस्ति। वयम् एवम् अग्रिमां कारिकां पठामः, तदनन्तरं तस्य विवरणं पश्यामः। स्वं रूपमिति कैश्चित्तु व्यक्तिः संज्ञोपदिश्यते। व्यक्तेः कार्याणि संसृष्टा जातिस्तु प्रतिपद्यते। पुनरेकवारं स्वं रूपमिति कैश्चित्तु व्यक्तिः संज्ञोपदिश्यते।
व्यक्ते कार्याणि संसृष्टा कार्याणि संसृष्टा जातिस्तु प्रतिपद्यते। जातिस्तु प्रतिपद्यते। पदच्छेदः स्वं रूपम् इति कैश्चित् तु व्यक्तिः संज्ञा उपदिश्यते। व्यक्तेः कार्याणि संसृष्टा जातिः तु प्रतिपद्यते। पुनरेकवारं स्वं रूपम् इति कैश्चित् तु व्यक्तिः संज्ञा उपदिश्यते। व्यक्तेः कार्याणि संसृष्टा जातिस्तु प्रतिपद्यते इति पदच्छेदः। तत्र एवमस्ति कश्चित् कश्चित् इति केचन अन्ये जनाः, केचन अन्ये पण्डिताः विद्वांसः। कश्चित् कश्चित् इति अन्ये केचन। स्वं रूपमिति स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रे, स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रे तदाधारेण तत्र यः अग्निशब्दः अस्ति तद् स्वं रूपमिति तद् व्यक्ति इति कल्प्यते। अग्निशब्दः व्यक्ति इति कल्प्यते। व्यक्तिसंज्ञा इति रीत्या उपदिश्यते इति उच्यते। कश्चित् तु स्वरूपमिति व्यक्तिसंज्ञा, स्वरूपमिति व्यक्तिः संज्ञा इति रीत्या, इति ब्रैकेट मध्ये देयम्, इति रीत्या इति रीत्या उपदिश्यते इति उच्यते इति कथयति इत्यर्थः। अर्थात् व्यक्तिरूपेण उपदिश्यते स्वं रूपम् इति। अर्थात् अग्निर्ढक् इति सूत्रे वर्तमानः यः अग्निशब्दः व्यक्ति, कारण स स्वरूपमस्ति, स्वरूपमस्ति तत् स्वं रूपं, स्वस्य रूपम्। अहम् आदौ एव उक्तवान्, कस्यापि शब्दस्य संज्ञिना सह अभिसम्बन्धात् प्राक्, अभिसम्बन्धात् पूर्वं तस्य स्वं रूपम् इति अर्थः भवति एव। इदानीमेव वयम् अद्यतन प्रथमकारिकायां वयं तत् पठितवन्तः। तर्हि तत्र तम् अंशं तर्हि तत्र यः वाचकः भवति, अग्निर्ढक् इति सूत्रे यः अग्निशब्दः भवति अथवा स्वं रूपम् इति यद् भवति तद् व्यक्तिः इति केचन कथयन्ति। तदेव कश्चित् तु स्वं रूपम् इति व्यक्तिः संज्ञा इति रीत्या उपदिश्यते। अग्निशब्द व्यक्ति संज्ञारूपेण उपदिश्यते। व्यक्ति व्यक्तेः कार्याणि संसृष्टा जाति प्रतिपद्यते। व्यक्तेः कार्याणि अर्थात शब्द व्यक्ति यः अग्निशब्दः तस्मात् ढकाति प्रत्ययः तदेव व्यक्तेः कार्याणि। व्यक्तेः कार्याणि इत्युक्ते यः शब्द व्यक्ति भवति तस्मात् शब्द व्यक्तेः अग्नेः ढक् इत्यादि कार्याणि तदेव शब्द व्यक्ति। अग्निर्ढक् इति शब्द व्यक्ति अग्नि, कार्याणि इत्युक्ते ढकादि कार्याणि। कार्याणि व्यक्तौ न भवति, तद् व्यक्तौ न भवति कार्याणि। व्यक्ति संसृष्टा जाति निष्ठम् अस्ति इति वदति। व्यक्ति संसृष्टा अर्थात शब्द व्यक्तौ सन्निहिता जाति निष्ठं भवति। तत्र यः यदा अग्नित्वम् इति जाति भवति
तत्र तदाश्रित्य भवति इत्यर्थः। अर्थात् सप्नी जाति भवति तस्मादेव ठगादि कार्याणि भवति जातेः इति अपरं विवरणम्। अर्थात् सप्न्या इत्युक्ते व्यक्ति, सप्नी इत्युक्ते जाति। तत्र संरूपम् इति सूत्रे व्यक्ति अग्निशब्दः सप्न्या, तस्य पुनः लक्ष्ये यः अग्निशब्दः भवति तद् जाति, अग्नित्वं जाति। व्यक्ति शब्दसंज्ञा द्वारा यस्य ढक् प्रत्ययः विधीयते सः प्रत्ययः कुतः भवति? सप्निनः भवति। व्यक्ति द्वारा अग्निर्ढक् इति सूत्रे अग्निशब्दः व्यक्ति, व्यक्ति द्वारा विधीयमानः ढकाति प्रत्ययः कुतः भवति इति? सप्निनः भवति। या सप्नी भवति तस्मात् भवति। सप्नी इति लक्ष्यस्थ अग्निशब्दः तस्मात् भवति। तर्हि तत्र जातौ कथं भवति प्रत्ययः? जाति इति अमूर्तमस्ति। जाति इति अमूर्तमस्ति खलु। वयं यदा वयम् एवं पश्यामः, गौः इति उक्तं, गामानय इति उक्तं। गामानय इति वदति चेत् गाम् इत्यस्य कः बोधः भवति? सास्ना लाङ्गूल ककुत गुर विषाण युक्तम् इति प्रत्यभिज्ञानं भवति। प्रत्यभिज्ञानं भवति। तर्हि गोत्वं, गोत्वस्य ज्ञानं भवति गाम् इति वदति चेत्। परन्तु गोत्वम् आनेतुं शक्नोति वा? गोत्वम् इति अमूर्तमस्ति। गोत्वम् आनेतुं न शक्नोति। तर्हि भवन्तः किम् आनयन्ति? गाम् आनयति। तस्य रहस्यं किमस्ति? गोत्व संसृष्टा अस्ति गौ। गोत्व संसृष्टा अस्ति इत्युक्ते गोत्व जाति युक्त द्रव्यमस्ति गौ। गाम् आनय इति वदति चेत् बक्री न आनयति। किमर्थं न आनयति? तत्र गोत्व संसृष्टता नास्ति। कारणं गाम् इत्युच्यते तदा सत्वरं भवतां मनसि सास्ना लाङ्गूल ककुत गुर विषाणवत् इति सम्प्रत्ययः भवति। एतेषां सम्प्रत्ययः भवति। सः सम्प्रत्ययः ज्ञानं भवति। गोत्वम् इत्यस्य ज्ञानं भवति। तद् गोत्वं यस्मिन् पदार्थे संसृष्टमस्ति, सन्निहितमस्ति, तं पदार्थम् आनयति। भवतां पुरतः पञ्च, यदा एक गजः अस्ति, एक अजः अस्ति, एक अश्वः अस्ति, एक गौ अस्ति। तर्हि गाम् आनय इति वदति चेत् भवन्तः अजं न आनयति, गजं न आनयति, अश्वं न आनयति, गामेव आनयति। किमर्थं गामेव आनयति? तस्य कारणं तत्र गोत्व जाति संसृष्ट द्रव्यं भवन्तः अन्विषन्ति। घटमानय इति वदति चेत् भवन्तः घटं पश्यति, तद् घटत्वबोधः भवति, तद् सः घटत्व जातिबोधः भवति, तद् जाति संसृष्ट पदार्थः भवति, जाति सन्निहित पदार्थः भवति, तमानयति। एवमेव अत्रापि किं भवति? अग्नि शब्दः इति भवन्तः व्यक्ति उच्चारणं सूत्रे करोति। तत् कार्यं ठकादि कार्यं कुत्र भवति? जातौ भवति। परन्तु जाति इति अमूर्तमस्ति। अमूर्तमस्ति इति कृत्वा जाति संसृष्ट अग्निशब्दे शब्दात् भवति इत्यर्थः। जाति संसृष्ट अग्निशब्दात्। यदा यदा वयं गोत्व संसृष्ट गोपदार्थः इव अग्नित्व संसृष्ट अग्निशब्दः, न इतरः शब्दः। यदा अहं पूर्वम् उक्तवान्,
गामानय इत्युक्ते अजं वा गजं वा न आनयति। एवमेवम् अग्नेः इति भवति इति वदति चेत् अग्नेः एव भवति, अन्यशब्देभ्यः न भवति इति। तत्र जातिसंसृष्ट पदार्थं जातिसंसृष्टशब्दस्य ग्रहणं भवति। तत् कम्पेर् करोतु। यदा यदा गो इति व्यक्ति गामानय इति वदामः चेत् तत्र गोत्वसंसृष्टपदार्थस्य पदार्थम् आनयति। एवमेवम् अग्निर्ढक् इति सूत्रे अग्निशब्द इति व्यक्ति उल्लेखः भवति चेत् तत्र वयं किम् आनयामः, किं पश्यामः? अग्निजाति, तत्र जाति संसृष्ट अग्निशब्दः भवति, तस्य अर्थः तु प्रतिपद्यते इति उक्तं। तत्र एवमस्ति, किमस्ति तत्र पुनरपि एकवारं तत् सप्नि जाति संसृष्ट जाति इति भवति। तस्मात् कारण जाति इति जातेः जाति इति अनित्यमस्ति, अमूर्तमस्ति। भवन्तः किं वदन्तु? अग्निशब्दात् परं ढक् प्रत्ययः इति भवति, अग्नित्वम् इति जाति भवति। जाति इति किमस्ति? जाति इति नित्यमस्ति, तस्य पूर्वं वा परं वा नास्ति। यत्र मूर्तद्रव्यमस्ति तस्यैव मूर्तपदार्थः अस्ति, तस्यैव पूर्वं वा परं वा भवति। गोत्वम् इति उक्तं। गोत्वम् इत्युक्ते तस्य पूर्वं वा परं वा अस्ति वा? नास्ति, तद् अमूर्तमस्ति। तदा तद् न तस्य पूर्वमस्ति न परमस्ति। तर्हि कथम् अग्निशब्दात् परं ढक् भवति? कारण अग्निशब्दः इति इदानीं लक्ष्यस्थ अग्निशब्दः जाति अस्ति। जाति अस्ति चेत् कथं भवति? तर्हि तदर्थमेव तत्र एक पौर्वापर्यं कथं स्वीकरोति? जाति संसृष्ट, तत्र जाति संसृष्ट सप्नि इति तत्र भवति। तदा एवं काल्पनिकं भवति। तत् एका कल्पना अस्ति एषा। एवं केचन आचार्याः एवं विवरणं कुर्वन्ति इति आचार्यस्य मतं। जाति व्यक्ति जाति इति तथा यदा यदा किं वदामः वयम् अग्नेर्ठक् इति सूत्रे वर्तमानः अग्निशब्दः व्यक्ति, लक्ष्यस्थ अग्निशब्दः जाति, तत्र जाति संसृष्ट व्यक्तिः प्रतिपद्यते, सः अर्थः भवति इति कृत्वा तथा अर्थबोधः भवति इति। व्यक्तिद्वारा जातेः पौर्वापर्यमादाय इति। व्यक्तिद्वारा जातेः पौर्वापर्यमादाय सूत्रार्थस्य उपपत्तिः भवति, तत्र प्रतिपद्यते इति विवरणम्। एतावदेव तत्र कश्चित् स्वं रूपमिति व्यक्तिः संज्ञा इति रीत्या उपदिश्यते इति उच्यते। व्यक्तेः कार्याणि व्यक्ति संसृष्टा जातिनिष्ठम् इति प्रतिपद्यते। तस्य अन्वयः पठामः एकवारं। स्वं रूपमिति कैश्चित्तु व्यक्ति सप्योपदिश्यते। व्यक्तेः कार्याणि संसृष्टा जातिस्तु प्रतिपद्यते।